नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणः सारावल्यां चतुर्ग्रहयोगचर्चामेव अहं करोमि। अत्र चतुर्ग्रहयोगे आगताः ग्रहाः आदित्यः, चन्द्रः, गुरुः, शुक्रश्च भवन्ति। तेषां योगे जातः पुमान् कीदृशः भवति इत्येव चर्चा अत्र अहं करोमि। एषः योगः सुयोगः एव भवति। अत्र आदौ प्रियप्रेक्षकाः श्लोकमिमं पठन्तु। सलिलमृगारण्यानां स्वामी स्यात् सौख्यवान् नृपतिपूज्यः शुक्रार्कगुरुशशाङ्कैः येगर्च्छगदैः पुमान्निपुणः। अतः अनन्तरं श्लोकस्य सारांशः एव वयमत्र चर्चां करोति। सः नरः, अस्मिन् योगे जातः नरः कः भवति? सः सलिलमृगारण्यानां स्वामी भवति। सः सलिलानां मृगारण्यानां च स्वामी भवति। सः जलाशयानां तद्वद् मृगयुक्तानां वनानां च अधिपः भवति। अस्मिन् काले अस्य श्लोकस्य महत् प्राधान्यमस्ति। अत्र वीगालाण्ड्, थण्डर्बोल्ट् प्रभृतयः विनोदमार्गकेन्द्राणि जनान् आकर्ष्य धनं सम्पादयति। ईदृशरीत्या गुजरात् राज्ये रिलयन्स् सङ्घस्य अन्तारा इति मृगसंरक्षणकेन्द्रः अस्ति। 300 किलोमीटर् यावत् पर्यन्ता एषा भूमिः ते टूरिसं द्वारा बृहद्धनं सम्पादयन्ति। अतः विदेशराष्ट्रेषु ईदृशरीत्या विदेशराष्ट्रेषु अपि प्रत्येकतया आफ्रिकन् राष्ट्रेषु कोङ्गो, केनिया इत्यादि राष्ट्रेषु बहवः मृगारण्य टूरिसं पद्धतिः वर्तमानः अस्ति। अतः एव सलिलानां मृगारण्यानां स्वामिनः भूत्वा ते धनं सम्पादयन्ति इत्यर्थः। पुनः सः जनः सौख्यवान् भवति। सौख्यमस्य अस्ति इति सौख्यवान्, सः ससुखं सः वसति इत्यर्थः। पुनः सः नृपतिपूज्यः भवति। नृपतिना पूज्यः नृपतिपूज्यः, सः राजपूज्यः भवति, राज्ञा सत्कृतः भवति इत्यर्थः। पुनश्च सः नरः निपुणः भवति। सः नैपुण्यं प्रकटयति। स्वकर्मणि सः निपुणः भूत्वा धनसम्पादनं करोति। सः राजवल्लभः भवति। सः सलिलानां मृगाधिवासदेशानां च स्वामी भवति। इति समीचीनफलमेव ईदृशयोगयुक्तः नरः लभते इत्यर्थः। धन्यवादः।